प्रथमः प्रश्नः भवति किं ततः पूर्वं वदामि यदि भवन्तः तत्र नूतनाः सन्ति सब्स्क्राइब् आदिकं तु कर्तुं शक्नुवन्ति नियुक्तिसम्पर्कीय सूचना यदि भवन्तः प्राप्तुम् इच्छन्ति तर्हि इन्स्टाग्राम् मध्ये अनुकरणं कुर्वन्तु वास्तविकरूपेण इदानीं तु दिनद्वयम् अभवत् कुत्रापि नियुक्तिसम्पर्कीय सूचना न आगता अतः न प्रेषितवान् अग्रे यदा कदापि नियुक्तिसम्पर्कीय सूचना आगच्छति अहं तत्र इन्स्टाग्राम् मध्ये पोस्ट् करोमि पुनश्च टेलिग्राम् मध्ये प्रविशन्तु इतः PDF इत्यादिकं प्राप्स्यन्ति एव अस्तु तर्हि समयः अभवत् समयात् पूर्वं किञ्चित् अद्य आरम्भः भवति प्रश्नः अस्ति पश्यन्तु प्रथमप्रश्नः अद्य केवलं कालिदासः महाकवि कालिदासः तस्य जीवनी सम्बन्धीय ये प्रश्नाः सन्ति तस्य कृति सम्पर्कीय ये प्रश्नाः सन्ति तानेव प्रश्नान् अद्य आलोचनां कुर्मः एव नमस्कारः गायत्री भगिनी नमस्कारः सर्वेषां कृते पुनश्च एकवारं नमस्कारः प्रथम प्रश्न अस्ति पश्यन्तु उत्तरमपि वदामः अभिज्ञानशाकुन्तलनाटकानुसारं महाकवि कालिदासः कस्य राजसभायाः श्रेष्ठकविः आसीत् अत्र प्रश्ने वदति अभिज्ञानशाकुन्तलानुसारं महाकवि कालिदासः कस्य राजसभायाः महाकविरूपेण वर्तते अथवा महाकवि भवति वयं वक्तुं शक्नुमः अत्र सम्यक् उत्तरं किं भवति विक्रमादित्यः अथवा महाराज भोजस्य श्रीहर्षस्य अथवा चन्द्रगुप्तमौर्यस्य अत्र सम्यक् उत्तरं किं भवितुमर्हति भवन्तः अपि अत्र उत्तरमपि वक्तुं शक्नुवन्ति एव अत्र किं सम्यक् उत्तरं भवेत् बहवः अत्र वदन्तः सन्ति ए इति सम्यक् अस्ति अग्रे अपि वदामः किञ्चित् एकेपि सन्ति उपस्थिताः किञ्चित् उत्तरं वदामः एव केवलं त्रयः तिस्रः एव वदन्ति 12 जनाः उपस्थिताः सन्ति किन्तु तिस्रः एव वदन्तः सन्ति सर्वे वदामः उत्तरम् अत्र किं सम्यक् उत्तरं भवति कालिदासः अभिज्ञानशाकुन्तलानुसारं कालिदासः कस्य राजसभायाः श्रेष्ठकविः आसीत् सम्यक् विक्रमादित्यः महाराजभोजस्य अथवा श्रीहर्षस्य अथवा चन्द्रगुप्तस्य किं सम्यक् उत्तरं भवति एकवारं वदन्तु सम्यक् उत्तरं सम्यक् अस्ति एव अत्र उत्तरं भवति विक्रमादित्यस्य इति अतः सम्यक् अस्ति ये केपि ए इति उक्तवन्तः तेषां सर्वेषामेव सम्यक् अस्ति क्षणमेकं द्वितीयं प्रश्नं पश्यामः मेघदूतानुसारं महाकवि कालिदासः कस्मिन् स्थाने जातः यदि भवन्तः मेघदूतं पठितवन्तः तत्र पूर्वमेघे एतस्मिन् विषये बहु सम्यक् रूपेण उल्लिखितः अस्ति मेघदूतखण्डकाव्यानुसारं महाकवि कालिदासः कस्मिन् स्थाने जातः सम्यक् एकेपि वाराणस्याम् उज्जैन्यां काशीनगरम् अयोध्यां सम्यक् येषाम् उत्तरं बी इति अस्ति तेषां कृते धन्यवादः बी एव सम्यक् उत्तरम् अत्र भवति किञ्चित् सामान्यरूपेण मेघदूतविषयं वदामि अत्र चर्चां कुर्मः अपि मेघदूतं वास्तविकरूपेण किं भवति एकं खण्डकाव्यं भवति गीतिकाव्यमपि भवति दूतकाव्यमपि जनाः वदन्ति एव यतोहि खण्डकाव्यक्षेत्रे कालिदासस्य खण्डकाव्यद्वयं भवति एकं भवति खण्डकाव्यं ऋतुसंहार इति प्रथमं काव्यं भवति द्वितीयं भवति मेघदूतम् इति प्रसिद्धम् अस्ति मेघदूतम् आधारीकृत्य न जाने बहव्यः कविताः अनन्तरं भिन्न कविभिः रचिताः भवति गीतिकाव्यमपि भवति यतोहि गानं कर्तुं शक्नुमः अतः गीतिकाव्यं भवति दूतरूपेण प्रेषयन् भवति अतः दूतकाव्यं भवति कदाचित् एवमपि प्रश्नः आगच्छति प्रथमं दूतकाव्यं किम् अस्ति कालिदासस्य तदैव भवन्तः मेघदूतम् इति वक्तुं शक्नुवन्ति तत्र मुख्यरूपेण अलगापुरी विषये वर्णनं भवति इत्युक्ते अलगापुरी मध्ये सः यक्षः निवसति तस्य गमनं भवति रामगिरिपर्वतं प्रति तत्र सः स्थित्वा पत्नीं प्रति सन्देशं प्रेषयति तस्मिन् समये केचन मुख्यबिन्दवः सन्ति स्मरणे स्थापयन्तु कस्मिन् ऋतु इत्युक्ते वर्षा ऋतुः भवति मासं भवति आषाढमासः भवति पूर्व मेघदूतस्य भागद्वयं भवति एकं भवति पूर्वमेघ अनन्तरं भवति उत्तरमेघ इति अतः पूर्वमेघे रामगिरि भवति रामगिरिपर्वते सः निवसति रामगिरितः अलगापुरीं प्रति सन्देशं प्रेषयति उत्तरमेघे यक्षस्य विरह दग्धसन्देशः एव वर्णनं भवति एव अतः अत्र सम्यक् अस्ति किम् उज्जयिनी एव अत्र सम्यक् विकल्पः भवति एव अस्तु परवर्ती तृतीयं प्रश्नं इतोपि किञ्चित् कुबेर इत्युक्ते सः कदाचित् प्रश्नः आगच्छति यक्षः कस्य निकटे एव किं कार्यं कुर्वन् आसीत् इति अथवा सेवकः आसीत् तत्र भवन्तः कुबेर इति वक्तुं शक्नुवन्ति तस्य निवासस्थानं अलगापुरी यक्षस्य नाम किम् आसीत् इत्युक्ते हेमामाली आसीत् पुनश्च यक्षिण्याः नाम किम् आसीत् इत्युक्ते विशालाक्षी आसीत्
कस्मात् सन्दर्भात् गृहीतं भवति इत्युक्ते पद्मपुराण अथवा ब्रह्मवैवर्तपुराण भवति। तत्र श्लोकसङ्ख्या भवति 15 अधिक 100। प्रथम पूर्वमेघे क्षम्यतां पूर्वमेघे 63 उत्तरमेघे 52 एवं प्रकारेण तत्रापि सत्रसङ्ख्या इत्युक्ते श्लोकसङ्ख्या भवति विभाजनम्। इतोपि तत्र एतदपि भवन्तः द्रष्टुमर्हन्ति। तत्र पूर्वमेघे वर्णितानाम् एव किं भवति नदीनां पर्वतानां नाम भवति। एतत् किञ्चित् स्मरणे स्थापयन्तु। स्थानानाम् अपि भवति, यथा कैलासपर्वतः भवति, मानसरोवर भवति, उज्जयिनी विषये वर्णनं भवति, रामगिरि विषये वर्णनं भवति। एतस्मिन् विषये अपि सामान्यरूपेण भवन्तः अपि स्मरणे स्थापयितुम् अर्हन्ति एव। अस्तु, अग्रे परवर्ती प्रश्नं प्रति गच्छामः। तृतीयप्रश्नः अस्ति। तृतीयप्रश्ने पश्यामः। बहु न्यूनः दर्शकाः सन्ति, 15 केवलम्। अस्ति कश्चित् वाक्विशेषः इति कः काम् अकथयत्? तृतीयप्रश्नः वदति अस्ति कश्चित् वाक्विशेषः इति कः कां वदति? रामः सीतां वदति, कालिदासः विद्युत्तमां वदति, अथवा श्रीहर्षः तस्य पत्नीं वदति, अथवा अश्वघोषः तस्य पत्नीं वदति? उत्तरं वदामः अत्र किं सम्यक् उत्तरं भवति? एकवारं वदामः अत्र किं सम्यक् भवति? बि बि इति वदन्तः सन्ति। सम्यक् सम्यक् सम्यक्, अत्र सन्देहः एव नास्ति। रामसीताम् इति कथं? प्रतिभा भगिनी, अत्र किञ्चित् ध्यानं वयं दद्मः। कालिदासः यदा किं ज्ञानं स्वीकृत्य गच्छति स्वगृहं प्रति, तस्मिन् समये एव कालिदासः विद्युत्तमाम् इत्युक्ते तस्य पत्नीं वदति अस्ति कश्चित् वाग्विशेषः इति। अतः सम्यक् उत्तरम् अत्र भवति तृतीयप्रश्नस्य बि विकल्पः इति। इत्युक्ते एतत् प्रश्नं पत्रमेव पूर्वमेव न सिद्धमासीत्। केचन यदा कालिदाससम्पर्के विशेषसत्रमासीत् तस्मिन् सन्दर्भे उक्तवन्तः प्रश्नोत्तराणां विषये किञ्चित् भवति इति, अतः अद्य स्थापितवन्तः एव। परवर्ती प्रश्नः अस्ति। अस्त्युत्तरस्यां दिशि देवतात्मा इति कस्य महाकाव्यस्य प्रथमश्लोकस्य प्रथमपादं भवति? वदामः अत्र सम्यक् उत्तरं किं भवति? सम्यक् सम्यक् सौम्यरञ्जनः सम्यक् अस्ति एव। ए इति कुमारसम्भवः, रघुवंशः, अभिज्ञानशाकुन्तलं, मेघदूतः इति चत्वारविकल्पाः सन्ति एव। सम्यक्। चतुर्थप्रश्नस्य एव अस्ति उत्तरास्यां दिशि देवतात्मा नाम हिमालय इति वाक्यं कुमारसम्भवस्य एव मङ्गलाचरणं भवति। मङ्गलाचरणस्य प्रथमवाक्यं भवति एव। तत् सम्यक् वाक्यं किं भवति, उत्तरं किं भवति? एतदेव भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। एतत् किञ्चित् स्मरणे स्थापनीयम् अस्ति एव, यतोहि अस्ति कश्चित् वाग्विशेषः एतत् पदत्रयम् आधारीकृत्य कालिदासः स्वकीयरचनां प्रारम्भं करोति। यथा अस्ति इति पदम् आधारीकृत्य अस्ति उत्तरास्यां दिशि देवतात्मा हिमालयो नाम नगाधिराजः इति वाक्यं कुमारसम्भवस्य एव किं भवति, मङ्गलाचरणस्य प्रथमं वाक्यं भवति। कश्चित् इति पदम् आधारीकृत्य कश्चित् कान्तः विरहगुरुणा स्वातिकारात् प्रमत्तः मेघदूतस्य एव किं भवति, प्रथमवाक्यम् अथवा मङ्गलाचरणस्य प्रथमवाक्यं भवति। परवर्ती अस्ति रघुवंशस्य प्रथमवाक्यम्, अर्थात् वागार्थः विव सम्पृक्तो वागार्थः प्रतिपत्तये जगतः पितरो वन्दे पार्वती परमेश्वरो। एतत् वाक्यं भवति रघुवंशस्य एव, अर्थात् अस्ति कश्चित् वाक्। एतत् किञ्चित् स्मरणे स्थापनीयम् अस्माकम्। अस्ति इति पदतः कुमारसम्भवस्य आरम्भः भवति, कश्चित् इति पदतः मेघदूतस्य आरम्भः भवति, वाक् इति पदतः रघुवंशस्य प्रारम्भः भवति। एतत् किञ्चित् अस्माकं स्मरणे स्थापनीयं भवति एव। कदाचित् प्रश्नः एतस्मात् सन्दर्भात् भवति एव। परवर्ती प्रश्नं पश्यामः। अत्र कुमारसम्भवविषये सामान्यरूपेण अपि उल्लिखितः अस्ति, यतोहि कुमारसम्भवसन्दर्भात् प्रश्नः आसीत्। कुमारसम्भवं भवति कालिदासस्य प्रथमं महाकाव्यं। सामान्यरूपेण कुमारसम्भवस्य संक्षिप्तविवरणीं वदामि। प्रथमं महाकाव्यं भवति। अत्र कुमारस्य जन्मविषये वर्णनं भवति। कुमारी इत्युक्ते कार्तिकेय, तद् स्कन्धपुराण, स्कन्ध इति तस्य अपरं नाम भवति। तस्य जन्म किमर्थं भवति? तारकासुरस्य वधनिमित्तं तस्य जन्म भवति। एतदपि स्मरणे स्थापयन्तु। कदाचित् प्रश्नः भवति कुमारसम्भवः कालिदासस्य प्रथमं महाकाव्यं किम् इत्युक्ते कुमारसम्भवं भवति। कुमारस्य जन्म किमर्थं भवति, अथवा कुमारस्य अन्यनाम किम् अस्ति? कुमारस्य अन्यनाम भवति कार्तिकेयः। तत्र तस्य अन्यनामपि स्कन्धः भवति। तारकासुरस्य वधनिमित्तम् एव तस्य जन्म भवति। पञ्चमहाकाव्यानि यानि अस्माकं सन्ति, तेषु पञ्चमहाकाव्येषु एतत् अन्यतमं भवति। कुमारसम्भवे हिमालयस्य वर्णना अस्ति, पार्वत्याः परिणयविषये अपि वर्णनं भवति, शिवपार्वती विवाहविषये अस्ति।
प्रश्नपि एतदैव भवति कुमारसम्भवे सर्गसंख्या का भवति कुमारसम्भवे सर्गसंख्या भवति 17। एतदपि स्मरणे स्थापयतु। हिमालयस्य पुत्री भवति मेनका, पुनश्च हिमालयस्य क्षम्यतां पुत्रः भवति मेनका एवं पुत्री या भवति सा भवति पार्वती अथवा उमा। कदाचित् कुमारसम्भव विषये विशेषरूपेण चर्चां कुर्मः एव। हा, इदानीम् एतदपि किञ्चित् स्मरणे स्थापयन्तु, कदाचित् प्रश्नः आगच्छति कति महाकाव्यानि सन्ति इति। तत्र महाकाव्यानां संख्या भवति 5। रघुवंशः, कुमारसम्भवम्, एतयोः रचनाकारः भवति कालिदासः, किरीटार्जुनीयं, शिशुपालवधः, नैषधीयचरितम्। एवं प्रकारेण 5 महाकाव्यानि सन्ति संस्कृतसाहित्यक्षेत्रे। रघुवंश पुनश्च कुमारसम्भव एतयोः रचनाकारः कः? मया तु उक्तमेव। अग्रे भवन्तः किरीटार्जुनीयम् इत्यस्य रचनाकारः कः अस्ति, पुनश्च शिशुपालवधस्य रचनाकारः कः अस्ति, नैषधीयचरितम् एतेषां रचना के कृतवन्तः भवन्तः तत् कामेण्ट् बाक्स् मध्ये वदन्तु एव एकवारम्। सम्यक् अस्ति। एकवारं वदामः एतेषां रचना के कुर्वन्ति इति। अग्रे अनन्तरं वदामः। अस्तु, सम्यक् अस्ति। परवर्ती प्रश्नं प्रति गच्छामः तर्हि एव। यदि न वदन्ति चेत् अग्रे गच्छामः, परवर्ती समये चर्चां कुर्मः एव महाकाव्यानां सम्पर्के एव। प्रश्नः अस्ति वागार्थो विव सम्पृक्तो वागार्थः प्रतिपत्तये इति कस्य महाकाव्यस्य प्रथमश्लोकस्य प्रथमपादम् अस्ति? कुमारसम्भवस्य, रघुवंशस्य, अभिज्ञानशाकुन्तलस्य अथवा मेघदूतस्य? किञ्चित् उक्तमेव। भारवी क्षम्यतां भारवी किरीटार्जुनीयं माघ शिशुपालबद्धं। सम्यक् गायत्री महापात्र, सम्यक् अस्ति। अग्रे वागार्थो विव सम्पृक्तो वागार्थो प्रतिपत्तये इति कस्य महाकाव्यस्य प्रथमं श्लोकस्य प्रथमं पादम् अस्ति? कुमारसम्भवस्य, रघुवंशस्य, अभिज्ञानशाकुन्तलस्य अथवा मेघदूतस्य? वदामः एकवारम्। अत्र सम्यक् उत्तरं किं भवति? सम्यक्, श्रीहर्ष नैषधीयचरितं। सम्यक् अस्ति, सम्यक्। ये केपि बि इति वदन्तः सन्ति तेषाम् उत्तरमेव सम्यक् अस्ति। उपस्थिताः तु बहु भवन्ति, किन्तु अत्र उत्तरं न लिखन्ति वास्तविकरूपेण। वागार्थो विव सम्पृक्तो वागार्थो प्रतिपत्तये इति कस्य महाकाव्यस्य प्रथमं श्लोकम् अस्ति? अत्र सम्यक् उत्तरं किम् अस्ति? रघुवंशस्य। रघुवंशस्य एव प्रथमं वाक्यं भवति वागार्थो विव सम्पृक्तो वागार्थो प्रतिपत्तये। एतत् तस्य मङ्गलाचरणं भवति। सामान्यरूपेण रघुवंशस्य परिचयं स्वीकुर्मः। एतदेकं महाकाव्यं भवति, अत्र संशयः नास्ति एव। 19 सर्गाः सन्ति, एतदपि स्मरणे स्थापनीयमस्ति। रघुवंशे जातः भवति इत्युक्ते 29 राजानां विषये अत्र वर्णनं भवति। सम्पूर्ण रघुवंशे इति नाम शब्दं श्रुत्वा एव अस्माकं ज्ञानम् आगच्छति किम् अस्ति इति। रघुवंशे इति शब्दस्य अर्थं किं भवति? रघुवंशे ये केपि नृपः नाम जन्मितः तेषां विषये एव अत्र वर्णनं भवति। अत्र संख्या भवति 29 राजानां। प्रथमराजा प्रथम इत्युक्ते दिलीपस्य वर्णनं भवति, अन्तिमे अग्निवर्ण तस्य विषये वर्णनं भवति। मुख्यतः रघुवंशे राजा दिलीपः, पत्नी तस्य सुदक्षिणा भवति, उभयोः सेवा भवति, नन्दिन्याः सेवा भवति। तस्यां पुत्रस्य जन्म भवति, यस्य नाम भवति रघु। रघु इति नामानुसारं रघुवंशस्य एव वर्णनं भवति एव। रघुवंशस्यपि अन्यनामापि इक्ष्वाकुवंश इति भवति। परवर्ती प्रश्नं पश्यामः। षष्ठप्रश्नः किमस्ति पश्यामः एकवारम्। एतेषु किं न कालिदासेन विरचितम् इति प्रश्नं करोति। एतेषु किं कालिदासद्वारा न विरचितम् अस्ति इति प्रश्नमस्ति अत्र। वदामः एकवारम्। अत्र सम्यक् उत्तरं किं भवति? एतेषु किं कालिदासेन न विरचितम्? मेघदूतं, रक्तसंहारः, बलोदयं, खण्डानखण्डम्। सम्यक्। ये केपि डी इति वदन्तः सन्ति तेषाम् उत्तरं सम्यक् अस्ति एव। सम्यक् सम्यक् डी इति भवति एव। खण्डानखण्डं, खण्डानखण्डखाद्यं सम्यक् अस्ति। खण्डानखण्डखाद्यम् एव सम्यक् उत्तरं भवति। खण्डानखण्डखाद्यम् इति। प्रारम्भिकसमये यद् खण्डकाव्यद्वयम् अस्ति मेघदूतं, ऋतुसंहार, एतयोः रचना तु प्रसिद्धं भवति। वास्तविकरूपेण वयं कालिदासस्य प्रसिद्धा कृतीनां विषये अधिकाधिक चर्चां कुर्मः। अतः वयं जानीमः मेघदूतं तस्य कृतिः अस्ति, ऋतुसंहारः तस्य कृतिः अस्ति इति। किन्तु ये अनन्तरमपि बहूनां कृतीनां विषये चर्चा तथा न भवति, यतोहि ताः कृतयः प्रसिद्धाः तथा न सन्ति।
किन्तु खण्डो न खण्डो खाद्य खण्डन खण्ड खाद्यम् एतत् कस्य कृतिः अस्ति एकवारं वयं कमेण्ट् बाक्स् मध्ये वदामः एव। हा, सम्यक् अस्ति एव, डी आप्शन् तु सम्यक् अस्ति, खण्डन खण्ड खाद्यम् इति। किन्तु एकवारं वदामः, खण्डन खण्ड खाद्यं खाद्यं कस्य? श्रीहर्ष। सम्यक्, गायत्री महोदय सम्यक् अस्ति। श्रीहर्षस्य एव कृतिः भवति खण्डन खण्ड काव्यम् इति। नैव, भासस्य नास्ति, भासः न भवति, क्षम्यतां, भासः अत्र न, भासस्य त्रयोदश नाटकानि एव भवति एव, एतत् स्मरणे स्थापनीयं भवति स्मिताराणीजी। भासस्य किं भवति? त्रयोदश नाटकानि सन्ति एव, तत्र एते न आगच्छन्ति। एकवारं कालिदासस्य कृतिः अपि एकवारं पश्यन्तु, महाकाव्यद्वयं भवति, इत्युक्ते एकं भवति कुमारसम्भवः, पुनश्च अस्ति रघुवंशः इति, द्वितीयः अस्ति रूपकम्, इत्युक्ते अत्र नाटकम् इति ज्ञातव्यमेव। नाटकत्रयम्, एकं भवति अभिज्ञानशाकुन्तलं, द्वितीयं भवति विक्रमोर्वशीयं, पुनश्च अस्ति मालविकाग्निमित्रम्, एवं प्रकारेण नाटकत्रयं भवति। पुनश्च किम् अस्ति? खण्डकाव्यद्वयम्, एकमस्ति मेघदूतं, पुनश्च अस्ति ऋतुसंहारः। प्रथमं किम् अस्ति? तस्य कृतिः अस्ति, प्रथमा कृतिः भवति ऋतुसंहारः इति। प्रथमं महाकाव्यं भवति कुमारसम्भवं, प्रथमं रूपकं भवति मालविकाग्निमित्रम्। एवं प्रकारेण तस्य सप्तकृतयः यः खलु साम्प्रतिकसमाजे प्रसिद्धः भवति, वास्तविकं भवति एतः एव कृतयः तस्य इति न, एतः कृतयः वास्तविकरूपेण तस्य प्रसिद्धाः सन्ति। कृतयः तु नाम किं बहव्यः सन्ति, तासु कृतिषु एव एतः सप्त अत्यन्तप्रसिद्धाः भवन्ति एव। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। रघुवंशसन्दर्भे प्रश्नः अस्ति, रघुवंशे कति सर्गाः सन्ति इति प्रश्नः अस्ति। रघुवंशे कति सर्गाः सन्ति? पूर्वमपि अस्माभिः चर्चा कृता अस्ति एव। रघुवंशे कति सर्गाः सन्ति? 20, 21, 22, 29। एकवारं वदामः, सम्यक् उत्तरं किम् अस्ति? रघुवंशे कति सर्गाः सन्ति? सम्यक् योचनाजी, स्मिताराणीजी सम्यक् सम्यक् अस्ति एव। येषामपि उत्तरं डी इति अस्ति तेषां सर्वेषामेव उत्तरं शुद्धं भवति। अतः रघुवंशे अस्माकं सर्गाणां संख्या भवति 29 इति। रघुवंशे अस्माकं या खलु किं भवति सर्गसंख्या 29 अथवा 90 इति वक्तुं शक्नुमः एव। उन्न इत्युक्ते न्यूनं भवति एकम्। स्वचिन्तयामि स्व आरभ्य, यतोहि महाविद्यालयेषु अपि अवकाशः अभवत् एव, अतः बहु समयः लभ्यते, अतः सार् PDF अतः सत्रद्वयं कुर्मः इति। तद् कार्यं चलति, PDF कार्यं चलति, PDF प्राप्स्यति, किञ्चित् अपेक्षां कुर्मः। PDF स्मिताराणीजी, तद् PDF विषयं चिन्तयन् अस्मि, तद् सम्पूर्ण एकं पुस्तकरूपेण प्रेषणीयम् इति, तद् कार्यं प्रचलन् अस्ति, शीघ्रं प्राप्स्यते परीक्षायाः पूर्वं। परवर्ती प्रश्नं प्रति गच्छामः। सुदक्षिणा कस्य पत्नी? सुदक्षिणा कस्य पत्नी अस्ति इति वदामः। उत्तरम् अत्र किं भवति? अष्टमप्रश्नः अस्ति, सुदक्षिणा कस्य पत्नी? महाराजा अजस्य, महाराजा मनोः, महाराजा दिलीपस्य, महाराजा रघोः। सम्यक्, येषामपि उत्तरम् ऑप्शन सी इति अस्ति तेषाम् एव उत्तरम् अत्र सम्यक् भवति। राजा दिलीपस्य एव पत्नी भवति सुदक्षिणा इति। इत्युक्ते रघुवंशे एव अत्र वर्णनं भवति सुदक्षिणा, पुनश्च राजा दिलीपस्य विषये। यदा सन्तानं न भवति, निसन्तानः भवन्ति, तस्मिन् समये ते गच्छन्ति वनं प्रति, तत्र नन्दिनी धेनुः एव किं तत्र सेवां कुर्वन्ति। अनन्तरमेव पुत्रसन्तानस्य प्राप्तिः भवति। तस्य किं भवति? तस्य नाम भवति रघु इति। तस्य नामानुसारं सम्पूर्णवंशस्य एव प्रशस्तिः भवति। अग्रे गच्छामः परवर्ती प्रश्नं प्रति। अत्र सम्यक् विकल्पः भवति ऑप्शन सी इति, सम्यक् एव। परवर्ती प्रश्नं प्रति गच्छामः। अस्ति डेस् कालिदासस्य भारवे अर्थगौरवं। शून्यस्थानम् अस्ति एकम्। अर्थगौरवम्, उपमा, रीति, पदलालित्यम्। अत्र वदामः नवमप्रश्नस्य उत्तरं किं भवति? सम्यक् ऑप्शन बी इति ये वदन्ति तेषां एव उत्तरम् अत्र सम्यक् भवति। सम्यक् पश्यन्तु, अत्र किम् अस्ति? पूर्णवाक्यं यदि वयं पश्यामः, एतद् वाक्यमपि प्रसिद्धं भवति। उपमा कालिदासस्य भारवे अर्थगौरवं, दण्डीनः पदलालित्यं, माघे सन्ति त्रयः गुणाः। एकवारं पुनश्च श्रावयामि। उपमा कालिदासस्य भारवे अर्थगौरवं, दण्डीनः क्षम्यतामेकम्,
हा, एकवारं पुनश्च अत्र सम्यक् विकल्पः किं भवति, उपमा इति भवति। अस्तु, अग्रे गच्छामः। पुनश्च एकवारं तदेव वाक्यं स्मारयामि। उपमा कालिदासस्य भारवे अर्थगौरवं दण्डीनः पदलालित्यं माघे सन्ति त्रयः गुणाः। एकवारं किञ्चित् स्पष्टं कुर्वन्तु, अत्र ध्वनिः सम्यक् अस्ति अथवा न भवति। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। दशमः प्रश्नः अस्ति, सम्यक् इति चिन्तयामि। अथवा कृत वाग्वारी वंशे अस्मिन् पूर्वशुरभिः इति श्लोकांशः कस्मिन् काव्ये अस्ति? अथवा कृत वाग्वारी वंशे अस्मिन् पूर्वसुरीभिः इति श्लोकांशः कस्मिन् काव्ये अस्ति? हाँ, सम्यक् एव। तत् कदाचित् मध्ये बैक्ग्रौण्ड् नॉइस् भवति, तद् त्यजामः एव। आगच्छति चेत् सम्यक् अस्ति एव। नमस्कारः सौम्यरञ्जन महोदय। महोदय नमस्कारः। हाँ, निश्चयेन जयदेव, विषये अग्रे चर्चां कुर्मः। इदानीं तु ममापि महाविद्यालये अवकाशः अभवत् एव। सर्वं लभ्यते, स्मिताराणीजी, सर्वं लभ्यते। इदानीं मम महाविद्यालये अवकाशः अभवत्, अतः प्रातः सायं दिवसे दिनद्वयं सत्रद्वयं कुर्मः इति अपि चिन्तनमस्ति एव। अस्तु, इदानीं प्रश्नं प्रति आगच्छामः। भिन्नविषये अनन्तरं चर्चां कुर्मः। अथवा कृत वाग्वारी वंशे अस्मिन् पूर्वसुरीभिः इति श्लोकांशः कस्मिन् काव्ये अस्ति? कुमारसम्भवे, रघुवंशे, मेघदूते, अभिज्ञानशाकुन्तले। एकवारं वदामः अत्र सम्यक् उत्तरं किं भवति। हा, सम्यक्, अत्र सम्यक् उत्तरं, येषाम् उत्तरं बी इति अस्ति तेषाम् अत्र सम्यक् उत्तरं भवति बी एव, रघुवंशे एव एतद् वाक्यं भवति। अथवा कृतवाग्वारी वंशे अस्मिन् पूर्वसुरीभिः। केचन कालिदासस्य कृतिषु केचन धातव्यविषयाः भवन्ति, तान् एकवारं स्मरणे स्थापयन्तु। वंशे इति कदाचित् कुत्रचित् आगच्छति चेत् तद् रघुवंश इति चिन्तयन्तु। मुख्यतः एतादृशः श्लोकः आगच्छन्ति, अतः तत्र किं भवति, यदि तत् कुत्रचित् वंशः इति शब्दः आगच्छति तद् रघुवंशसम्बन्धी अस्ति इति चिन्तनीयमस्ति एव, अन्यथा अन्येषु स्थानेषु तथा न आगच्छति। परवर्ती प्रश्नः अस्ति, एकादशः प्रश्नः। अथवा क्षम्यतां, प्रजानाम् एव भृत्यर्थं शताभ्यो बलिम् अग्रहीत सहस्र गुणम् उत्स्रष्टुम् आदतैः रंसरभिः। अत्र कस्य राज्ञः सुशासनविषये कथितमस्ति? एकादश प्रश्नः अस्ति। एकादश प्रश्नस्य उत्तरं वदामः। महाराज रघोः, महाराज दशरथस्य, महाराज रामस्य अथवा महाराज दिलीपस्य। सम्यक् उत्तरं किं भवति, एकवारं भवन्तः अत्र कामेण्ट् बाक्स् मध्ये वदन्तु एव। कस्य राज्ञः सुशासनविषये वर्णनं भवति एव। सम्यक्, दशरथस्य विषये रघुवंश वास्तविकरूपेण दशरथस्य तथा प्रशंसा न भवति। यथा प्रशंसा प्रारम्भिकसमये दिलीपस्य अनन्तरं रघुः भवति, तथा दशरथस्य नास्ति तत्र महत्त्वं। हाँ, सम्यक् अस्ति, अत्र सम्यक् विकल्पः भवति। महाराज दिलीपस्य एव अत्र किं भवति, सुशासनविषये अर्थवर्णनं भवति एव। परवर्ती प्रश्नं पश्यामः। कुमारसम्भवे कति सर्गाः सन्ति? 16, 17, 18 अथवा 29। कुमारसम्भव इति महाकाव्ये कति सर्गाः सन्ति? 16, 17, 18 अथवा 29। एकवारं वदामः, तत् कामेण्ट् बाक्स् मध्ये अत्र किं सम्यक् उत्तरं भवति। हाँ, कुमारसम्भवे कति सर्गाः सन्ति? सम्यक् एव। हाँ, येषाम् उत्तरं किम् इति अस्ति, बी इति अस्ति, तेषां किम् अत्र सम्यक् उत्तरं भवति। क्षम्यतां, हाँ, अग्रे अग्रे सम्यक्। कुमारसम्भवे कति सर्गाः सन्ति इत्युक्ते कुमारसम्भवे अत्र सर्गाणां संख्या भवति 17 एव। हाँ, एकवारं भवन्तः एतदपि विलिख्य प्रेषयन्तु, प्रत्येकस्मिन् सर्गे किं कुत्र उल्लिखितः अस्ति, एतत् किञ्चित् वयं स्मरणे स्थापयामः। सम्यक्, अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। 13 प्रश्नः अस्ति। हाँ, एकस्मिन् दिवसे सम्पूर्ण कुमारसम्भवविषये चर्चां कुर्मः। कस्मिन् सर्गे किम् उल्लिखितः अस्ति तस्मिन् विषये यदा चर्चां कुर्मः तदा एव 17 सर्गाणां विषये तत्र सम्पूर्णरूपेण चर्चा भविष्यति एव। अकिञ्चन सन् प्रभव ससम्पदा त्रिलोकनाथ पितृसद्यगोचरः इति श्लोकः कस्मात् महाकाव्यात् आनीतः? सम्यक् अस्ति एव, बहूनाम् उत्तरं कुमारसम्भवात् इति अस्ति, सम्यक् उत्तरम् अस्ति।
हा, सम्यक् उत्तरमेव, तत् सम्यक् अस्ति। कुमारसम्भवः कथम् एतत् ज्ञातव्यं, ये खलु उत्तरं न वदन्ति किन्तु अवगच्छन्ति अथवा ज्ञातुं न पारयन्ति तेषां कृते वदामि कथम् एतद् भवन्तः ज्ञास्यन्ति। यदि महाकाव्ये इति वदति, पुनश्च शिवस्य नाम यदि तत्र अस्ति तद् तत्र स्मरणे स्थापयन्तु, तद् कुमारसम्भवात् इति नाटकविषये भवति चेत् तद् भिन्नम् इति चिन्तयितुं शक्नुवन्ति। किन्तु अत्र पश्यन्तु त्रिलोकनाथ इति अस्ति, त्रिलोकनाथ अस्ति, पुनश्च किं वदति, महाकाव्यम् इति वदति। महाकाव्येषु भवन्तः पश्यन्तु महाभारतं तु न भवति। महाकाव्ये इत्युक्ते महाभारतमपि तत्र कदाचित् योजयितुं शक्नुमः, स तु भिन्नविषयः अस्ति। मेघदूतम् अपि न भवितुमर्हति। संस्कृतसाहित्ये पञ्चमहाकाव्यं भवति, तत्र महाभारतं न आगच्छति, तत्रापि मेघदूतमपि न आगच्छति। अतः सम्यक् उत्तरम् अत्र किं भवति, आप्शन् किं भवति, क्षणमेकं, हा सम्यक् अस्ति एव, तद् ए इति एव भवति एव। त्रिलोकनाथ अत्र विकल्पः अपि उपरि अधः अस्ति, तत्रापि अहं किञ्चित् कन्फ्यूस् अभवम्। कुमारसम्भवात् इति भवति। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। शुश्रूषस्व गुरुन् कुरु प्रियसखी वृत्तिं सपत्नी जने इति श्लोकांश कस्मात् आनीतः। उत्तरं वदामः। शुश्रूषस्व गुरुन् कुरु प्रियसखी वृत्तिं सपत्नी जने इति श्लोकांश कस्मात् आनीतः। कुमारसम्भवात् अथवा मेघदूतात्, रघुवंशात् अथवा अभिज्ञानशाकुन्तलं। पश्यामः किं भवति। उत्तरं वयं तावत्पर्यन्तं वदामः एव। हा, सम्यक्। चतुर्दशप्रश्नस्य उत्तरं डी इति बहवः वदन्तः सन्ति। आप्शन् अत्र डी एव भवति, सम्यक् उत्तरम् इति भवति एव। एतद् वाक्यं अभिज्ञानशाकुन्तलतः गृहीतः भवति। मन्ये ममापि स्मरणे न आगच्छति, प्रायः चतुर्थ अङ्क इति अहं भावयामि। कस्मात् अङ्कात् अस्ति एतदपि भवन्तः कामेण्ट् बाक्स् मध्ये अपि वक्तुम् अर्हन्ति, कस्मात् अङ्कतः एतद् गृहीतम् अस्ति। अस्तु, हाँ, किमस्ति अत्र, सार् करेक्ट् नम्बर् पै नम्बर् दियन्तु जानीमः। हाँ, तद् कुत्रचित् अशुद्धं भवति वास्तविकरूपेण। स्मिताराणी महोदय, तद् कुत्रचित् एव अशुद्धं भवति, न तु सर्वत्र। तद् सीरियल् नम्बर् अत्र यथा आसीत् CB इति, केषुचित् स्थानेषु सामान्यटङ्कणं भवति एव। चतुर्थे एव, सम्यक्। चतुर्थे एव यदा किं तत्र दुष्यन्तनिकषः प्रेषयति तस्मिन् समये तद् वाक्यं वदति इति भावयामि। परवर्ती समये अस्ति त्रोटकम्। कं त्रोटकम् इति उच्यते। अभिज्ञानशाकुन्तलं विक्रमोर्वशीयं स्वप्नवासवदत्तं कुमारसम्भवम् इति। इत्युक्ते कालिदाससम्पर्कः अस्ति, अतः वक्तुं शक्नुमः एव। कं त्रोटकम् इति उच्यते। अभिज्ञानशाकुन्तलं विक्रमोर्वशीयं स्वप्नवासवदत्तम् अथवा कुमारसम्भवम्। एतेषु त्रोटकम् इति किम् उच्यते। एकवारं वदामः कामेण्ट् बाक्स् मध्ये सम्यक् उत्तरं किं भवति इति। सम्यक्, हाँ, बहूनाम् उत्तरम् अस्ति बी इति। सम्यक् एव अस्ति, अत्र सम्यक् विकल्पः भवति बी एव, विक्रमोर्वशीयम् इति। पश्यन्तु, नाटकसन्दर्भात् अस्ति, यत् कुमारसम्भवः न भवितुम् अर्हति। यतोहि कुमारसम्भवः एकं किम् अस्ति, महाकाव्यम् अस्ति, अतः कुमारसम्भवम् अशुद्धं भवति। कालिदासस्य सन्दर्भे चर्चा भवति, अतः स्वप्नवासवदत्तम् अपि नास्ति, अतः सम्यक् किं भवति अत्र, विक्रमोर्वशीयम् इति। सामान्यरूपेण विक्रमोर्वशीयविषये अपि चर्चामपि अग्रे कुर्मः एव। विक्रमोर्वशीयं नाटके कः नायकः। विक्रमोर्वशीय नाटके कः नायकः अस्ति। उदयनः, दुष्यन्तः, पुरुरव अथवा रामः। वदामः अत्र सम्यक् उत्तरं किं भवति। विक्रमोर्वशीय नाटके कः नायकः भवति। उदयनः, दुष्यन्तः, पुरुरवः अथवा रामः। सम्यक्, अत्र सम्यक् उत्तरं किं भवति, पुरुरव एव तत्र किं भवति, नायकः भवति। सामान्यरूपेण विक्रमोर्वशीयं विषये चर्चां कुर्मः। दुष्मन्तः, अरे स्मिताराणीजी, दुष्मन्तः नास्ति, दुष्यन्तः भवति। दुष्यन्तः अभिज्ञानशाकुन्तले अस्ति, तत्रैव सः नायकः भवति। अभिज्ञानशाकुन्तले तदपि दुष्मन्तः इति न भवति, किञ्चित् स्मरणे स्थापनीयम् अस्ति एव। हाँ, अत्र सामान्यरूपकं नाटकम् इत्येव, तद् त्रोटकमपि भवति। विक्रमोर्वशीयं नाटकविषयः अस्ति, 5 अङ्कात्मकनाटकम् अस्ति। यथा भवन्तः अभिज्ञानशाकुन्तलं पश्यन्ति, अभिज्ञानशाकुन्तलं 7 अङ्कात्मकम् अस्ति, तथा विक्रमोर्वशीयं किं भवति, 5 अङ्कात्मकं भवति। अत्र 5 अङ्काः सन्ति एव। अत्र नायकः यः भवति सः पुरुरव इति अस्ति, सः राजा अस्ति एव। एतदपि स्मरणे स्थापयन्तु। परवर्तिसमये तत्र नायिका का अस्ति, उर्वशी इति अस्ति। उभयोः प्रेमविवाहविषये तत्र वर्णनं भवति। पुरुरव यः अस्ति सः किं भवति, चन्द्रवंशीय राजा अस्ति।
उर्वशी तु वयं जानीमः एव, स तु अप्सरा अस्ति। एतयोः एव विषये तत्र किम् अस्ति, सम्यक् रूपेण वर्णनं भवति एव। अधिकाधिक वयं कालिदासस्य रचनासु एतादृश शृङ्गाररसस्य अधिकाधिकप्रयोगं वयं पश्यामः। यथा अभिज्ञानशाकुन्तलं भवतु, तत्रापि प्रणयविषयवर्णनं भवति। विक्रमोर्वशी अपि तथैव समानरूपेण एव अस्ति। मालविकाग्निमित्र अपि तथैव अस्ति। तद् अत्रापि भवन्तः द्रष्टुमर्हन्ति। महाकाव्ये कुमारसम्भवे अपि मध्ये अपि तथा वर्णनं भवति। पुनश्च मेघदूते अपि तथैव वर्णनं भवति। यतोहि तत्र विच्छेदः भवति, तथापि तत्रापि किं प्रणयविषये अधिकाधिकवर्णनं भवति एव। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। 17 प्रश्नं पश्यामः। मालविका अग्निमित्रम् इति नाटकस्य मुख्यनायिका का भवति? सम्प्रति मालविका अग्निमित्रसन्दर्भे अस्ति एव। मालविका अग्निमित्रम् इति नाटकस्य का मुख्यनायिका अस्ति? मालविका अथवा वासवदत्ता अथवा इन्दुमती अथवा शकुन्तला? उत्तरम् अत्र वदामः। अत्र किं सम्यक् उत्तरं भवितुमर्हति? मालविका अग्निमित्रम् इति नाटकस्य का मुख्यनायिका भवति? मालविका, वासवदत्ता, इन्दुमती, शकुन्तला। सम्यक् अस्ति एव। बहूनां यद् उत्तरम् अस्ति तदेव शुद्धमस्ति। योचना महन्त तद् सी इति नास्ति भो, ए इति भवति। शुद्धम् उत्तरम् अत्र किं भवति? 17 प्रश्नस्य शुद्धम् उत्तरं भवति मालविका अग्निमित्रम् इति नाटकस्य का मुख्यनायिका इत्युक्ते अत्र उत्तरं भवति मालविका इति। महोदय, प्रतिदिनं 8:15 कक्षा भविष्यति वा? निश्चयेन। तथैव चिन्तयन्तु, प्रतिदिनमेव 8:15 एव कक्षा भविष्यति इति। मालविका अग्निमित्र इति नाटके मालविका अग्निमित्रमपि तदपि किं भवति? कालिदासस्य प्रथमं नाटकं भवति। मालविका अग्निमित्रं कालिदासस्य प्रथमं नाटकं भवति एव। सामान्यरूपेण मालविका अग्निमित्रविषये अपि चर्चां कुर्मः एव। यथा पश्यन्तु, एतत् कालिदासस्य प्रथमं नाटकम् अथवा रूपकं भवति। एकः धातव्यः बिन्दुः भवति। अतः शृङ्गाररसस्य अधिकाधिकः प्रयोगः अस्ति। तत्र मालवदेशस्य राजकुमारी इति भवति मालविका। परवर्ती समये भवति विदिशादेशस्य राजा भवति अग्निमित्रम्। एतयोः प्रेमविवाहविषये एव अत्र किं भवति? वर्णनं भवति एव। अस्तु, किमस्ति सार प्लीज कहतु आपण जहाँ पढ़ाऊँ तार बुक की नोट्स मिल कि केमिति पायु कहतु। तद लभ्यते पुस्तकम्। इदानीं नोट्स तो पुरातनं यत् PDF अस्ति तद् टेलिग्राम मध्ये अस्ति। पुरातनं यत् किमपि कालिदासविषये भवतु, संस्कृतसाहित्यशिक्षणविषये भवतु अथवा यत्किमपि, तत्सर्वं टेलिग्राम मध्ये अस्ति। तद् इदानीं ग्रहीतुम् अर्हन्ति। इतोपि नूतनम् एकं भवति कार्यम्, इत्युक्ते बृहत् PDF इत्यस्य। तद् नाम इतोपि 5-6 दिनाभ्यन्तरे भवन्तः प्राप्स्यन्ति इति भावयामि। प्रतिदिनम् एव 8:15 कक्षा भवति, अग्रे अपि भविष्यति, परीक्षा पर्यन्तम् इति चिन्तनीयमस्ति एव। अस्तु, मालविका अग्निमित्रविषये अपि सामान्यरूपेण ज्ञातवन्तः। अग्रे परवर्ती प्रश्नं प्रति गच्छामः। औषधीनां पतिः कः अस्ति? प्रश्नः अस्ति, औषधीनां पतिः कः अस्ति? सूर्यः, चन्द्रः, अरुणः, अश्विनौ? वदामः एकवारम्। औषधीनां पतिः इति कः अस्ति? सम्यक् अस्ति, वदामः एकवारम्। किम् उत्तरं भवति? डी? अयि भो, डी इति नास्ति, बी। महान्ति जी सा नमस्कारः। सी। बहूनाम् उत्तरं भिन्न भिन्न एव अस्ति। एतद् सम्यक् उत्तरं किं भवति? अत्र सम्यक् उत्तरं भवति औषधीनां पतिः इति चन्द्रः भवति। एकवारं तद् अभिज्ञान चन्द्रमा इति, सत्यं सत्यं। तद् किं भवति? अहम् एकवारं तद् श्लोकमपि प्रयासं करोमि, दृष्ट्वा सूचयामि इति। 4th अङ्के एव अस्ति। 4th अङ्के एव तद् श्लोकः भवति। किमस्ति सम्यक्तया न जानामि। क्षम्यतां, चिन्ता नास्ति। औषधीनां पतिः किं भवति? चन्द्रः इति भवति। तदेकवारं श्लोकं सूचयामि। चतुर्थ अङ्के एव अस्ति। तद् इदानीं स्मरणे न आगच्छति कुत्र अस्ति इति। अस्तु, अनन्तरम् अहं कदाचित् तद् श्रावयामि कुत्र अस्ति, किमस्ति, इदानीं न
आश्रमे यः अस्ति, आश्रमे किं भवति तस्य नाम विस्मरामि, यः तत्र आश्रमे भवति शिष्यः भवति, सः एव किं करोति, कण्व ऋषिम् उत्थापयितुमेव इच्छति। तस्मिन् समये एव सः चन्द्रमां पश्यति, चन्द्रमां दृष्ट्वा एतत् वाक्यं वदति एव। यद् प्रातःकालीनदृश्यः भवति तदेव अत्र वर्णनं भवति एव। अस्तु, अग्रे गच्छामः। परवर्ती प्रश्नः, अत्र चन्द्र इति शुद्धम् उत्तरं भवति एव। परवर्ती प्रश्नः अस्ति, भ्रमरात् शकुन्तलायाः रक्षा कः करोति? भ्रमरात् शकुन्तलायाः रक्षा कः करोति? वदामः एकवारम् उत्तरं। नवदश प्रश्नस्य सम्यक् उत्तरं किं भवति? अनुसया, दुष्यन्तः, गौतमी, कण्वः। सम्यक् अस्ति एव। अत्यन्तं सरलः प्रश्नः एव अस्ति। अत्र संशयः अपि कस्यचित् मनसि अपि न भवेत् एव। तत्र भ्रमरात् शकुन्तलायाः रक्षा कः करोति इत्युक्ते दुष्यन्तः एव अत्र करोति एव। सम्यक् अस्ति। हाँ, किं महान्ति जी सार आपण क्लास देखिले आपण क्वेश्चन गुड़िकर आंसर डिफिकल्ट हेनी? किं भवतः अर्थं किम् अस्ति अहमपि ज्ञातुं न शक्नोमि एव। अस्तु, परवर्ती प्रश्नं प्रति गच्छामः। अर्थो हि कन्यां परकीय एव कः कथयति? दुष्यन्तः, गौतमी, सङ्गरवः, कण्वः। अर्थो हि कन्या परकीय एव, एतद् वाक्यं कः वदति? 18 प्रश्ने अपि सन्ति वा केचन? यद् 9 प्रश्नः आगतमस्ति। सम्यक् अस्ति एव। उत्तरं 20 एव भवति। प्रश्नस्य उत्तरं किं भवति? डी इति। सम्यक् अस्ति। किं भवति? चतुर्थाङ्के एव तत्र कण्व एव वदति यत् कन्यानां जन्म एव भवति परगृहगमनम् इति, पतिगृहगमनम् इति एव स वदति एव। हा, तद् इदानीं प्राप्तवान् एव। तद् एतस्य प्रश्नस्य किम् आसीत्? प्रश्नः औषधीनां पतिः। 18 प्रश्नः यत् आसीत् औषधीनां पतिः कः इति, तस्य प्रश्नस्य उत्तरं चन्द्रः इति उक्तवान्। तद् भवति किम्? अभिज्ञानशाकुन्तलम् इति स्मरणे स्थापयन्तु। तत्र चतुर्थ अङ्कस्य द्वितीयश्लोकः भवति एव। द्वितीयश्लोकः भवति। तत्र श्लोकम् एकवारं वदामि, स्मरणे स्थापयन्तु। याति एकतो अस्तशिखिरं पतिऔषधीनाम् आविष्कृतवरुणशरो एकतो अर्कः तेजद्वयस्य युगवत् व्यसनो द्वयाभ्यां लोको नियमत्य इव एष दशान्तरेषु। एतत् तत्र श्लोकः भवति। इत्युक्ते तद् चतुर्थाङ्कस्य द्वितीयः श्लोकः भवति। एतत् स्मरणे स्थापनीयमस्ति। औषधीनां पतिविषये कुत्र उल्लिखितः अस्ति इत्युक्ते द्वितीयश्लोके उल्लिखितः भवति। याति एकतो अस्तशिखिरं पति औषधीनाम् आविष्कृतौ अरुणौषरः एकतो अर्कः। इत्युक्ते एकस्मात् भागात्, इत्युक्ते यदस्माकं प्रातःकालीन दृश्यः भवति तस्मिन् सन्दर्भे किं भवति? एकस्मिन् स्थाने चन्द्रस्य अस्तं भवति। चन्द्र इत्युक्ते औषधीनां पति भवति चन्द्र, तस्य अस्तं भवति। अन्यस्मात् स्थानात् सूर्यस्य, अरुणस्य एव उदयं भवति। एतदेव तत्र वदति एव। परवर्ती प्रश्नः 21 प्रश्नं प्रति गच्छामः। 21 प्रश्नं तु अभवत् एव। 21 प्रश्नं पश्यामः एव। अभिज्ञानशाकुन्तलस्य नाटकस्य उपजीव्यम् अस्ति। अभिज्ञानशाकुन्तलं यद् अस्माकं नाटकम् अस्ति तस्य नाटकस्य उपजीव्यं किम् अस्ति? भागवतपुराण, रामायणं, महाभारत अथवा वेदाः? सम्यक् उत्तरम् अत्र किं भवति? भवन्तः वक्तुं शक्नुवन्ति एव। अभिज्ञानशाकुन्तलस्य नाटकस्य उपजीव्यं किम् अस्ति? सम्यक् एव। तत्र अभिज्ञानशाकुन्तलं नाटकस्य उपजीव्यं भवति महाभारतम् इति। रामायणं नास्ति भो। रामायणं नास्ति। अभिज्ञानशाकुन्तलविषये अधिकं चर्चां न कुर्मः। तत्र तु जानीमः एव, अभिज्ञानशाकुन्तलं नाटके सर्वाधिकप्रयुक्तः छन्दः अस्ति। अभिज्ञानशाकुन्तलनाटके सर्वाधिकप्रयुक्तः छन्दः कः भवति? आर्या, वसन्ततिलका अथवा शार्दूलक्रीडितम् अथवा अनुष्टुप्? वदामः सम्यक् उत्तरं किं भवति? सम्यक्, आर्या छन्दस्य एव अधिकाधिक अभिज्ञानशाकुन्तले एव प्रयोगः भवति एव। अग्रे चर्चां कुर्मः। एतत् तु सामान्यरूपेण भवति एव, अतः अधिकः चर्चायाः आवश्यकता अपि न भवति एव। परवर्ती प्रश्नः अस्ति 23 प्रश्नः अस्ति। कालिदासस्य रीतिः अस्ति। कालिदासः कीदृशरीतेः कविः अस्ति? वैदर्भी, लाठी, गौडी, पाञ्चाली, क्षम्यतां। हाँ, वदामः सम्यक् उत्तरम् अत्र किं भवति? कालिदासस्य रीतिः अस्ति
कस्य रीतेः कवि भवति? सम्यक् सम्यक् सम्यक्, सम्यक् एव, वैदर्भी रीतेः एव कालिदास किं भवति? कवि भवति एव। परवर्ती प्रश्नं पश्यन्तु। या सृष्टि समुर अधः रेखाङ्कितपदे प्रकृति प्रत्ययौ स्तौ, एतत्तु भवन्तः ज्ञातुं पारयन्ति एतद् कुतः अस्ति इति। या सृष्टि सृष्टुराध्या इति भवति, किन्तु समुराध्या इति अपतेव मङ्गलाचरणम् अस्ति एव अभिज्ञानशाकुन्तलस्य। या सृष्टि सृष्टुराध्या इति भवति, तस्मिन् स्थाने सृष्टुस्थाने समुराध्या इति अभवतेव। त्यजामः एव, प्रश्नं ज्ञातवन्तः इति चिन्तयामि। अत्र प्रकृतिप्रत्ययः किं भवति पश्यामः चेत् अत्र प्रकृतिप्रत्ययः भवति किं? सृजुयुक्त तीन्, सृष्टिमध्ये सृजु इति भवति, रेखाङ्कित सृष्टिस्थाने अस्ति। अतः सम्यक् उत्तरं भवति सृजुयुक्तस्तीन् सृष्टिः इति। परवर्ती प्रश्नं प्रति गच्छामः। 25 प्रश्नः अस्ति। सम्यक्, सृजुयुक्त तीन् इति। को अन्य हृतवहात् दग्धुं प्रभवति सूक्तिः उद्धृतो अस्ति? अभिज्ञानशाकुन्तलात् अथवा परवर्ती समय किं भवति? नीतिशतकात्, उत्तररामचरितात् अथवा मेघदूतात्। को अन्य हूतवहात् दग्धुं प्रभवति सूक्ति कुतः गृहीतं भवति? अभिज्ञानशाकुन्तलम् अथवा नीतिशतकात् अथवा उत्तररामचरितात् अथवा मेघदूतात्। वदामः अत्र सम्यक् उत्तरं किं भवति? सम्यक् अत्र उत्तरं भवति एव, यथा भवन्तः उक्तवन्तः, अभिज्ञानशाकुन्तलात् एव तद् वाक्यं गृहीतं भवति एव। 26 प्रश्नः अस्ति। अभिज्ञानशाकुन्तलं नाटकस्य मङ्गलाचरणे कालिदासः कस्य वन्दनम् अकरोत्? अत्यंत सरल प्रश्न एव अस्ति। अभिज्ञानशाकुन्तलस्य नाटकस्य मङ्गलाचरणे कालिदासः कस्य रचना कस्य वन्दनं करोति? वदामः एकवारम्। अत्यंत सरल प्रश्नः अस्ति एव, अत्र संशयः अपि कस्यापि न भवेत् एव। अष्टमूर्तिशिवस्य इति सम्यक् अस्ति। अष्टमूर्तिशिवस्य वन्दनं तत्र करोति एव। अत्यंत सरलाः प्रश्नाः सन्ति, अतः अधिकमपि समयम् अत्र व्ययं न करोमि। गण्डस्य उपरि पिण्डकः, गण्डस्य उपरि पिण्डकः इति, क्षम्यताम् अत्र मध्ये मध्ये अपि सन्देशः आगच्छति। गण्डस्य उपरि पिण्डकः सम्भूतः इति कथयति। गण्डस्य उपरि पिण्डकः सम्भूतः इति कः कथयति? दुष्यन्तः, कणुः, विदूषकः अथवा शारद्गदः, शारद्वत् इति अस्ति अत्र। अस्तु, वदामः एव। गण्डस्य उपरि पिण्डकः सम्भूतः इति कः कथयति? सी, सम्यक् अस्ति एव। अत्र सम्यक् येषामपि उत्तरम् आप्शन् सी इति अस्ति, सम्यक् अस्ति। द्वितीय अङ्के भवति। द्वितीय अङ्के एव अत्र किं भवति? गण्डस्य उपरि पिण्डकः इति विदूषकः वदति। किं भवति? यदा नाम ते किं मृगयार्थं ते अगच्छन्तः, तस्मिन् समये राजा शकुन्तलां पश्यति, अतः तस्मिन् समये विदूषकः वदति मृगयार्थं तु वयं गत्वा अत्यन्तं क्लान्तः, तथापि तत्रैव किम् अभवत्? राजा शकुन्तलां दृष्ट्वा इदानीं शकुन्तलामेव भजति, अतः गण्डस्य उपरि पिण्डकः भवति इति सः तद् वदति एव। परवर्ती प्रश्नं प्रति गच्छामः। क्षम्यताम्, सर्वम् अत्र आगच्छति मध्ये मध्ये। अस्तु, उपमा सम्राट् अस्ति। उपमा सम्राट् कः भवति? भारवी, भासः, कालिदासः, भवभूति। वदामः अत्र उपमा सम्राट् इति कः भवति? सम्यक् अस्ति एव, अत्यन्त सरलः प्रश्नः अस्ति। उपमा सम्राट् कालिदासः एव अस्ति। उपमा कालिदासस्य वाक्यमपि प्रसिद्धं भवति। परवर्ती समये 29 प्रश्नः अस्ति। भवितव्यानां द्वाराणि भवन्ति सर्वत्र सूक्ति अस्ति कुतः गृहीतम् अस्ति? मेघदूतात्, नीतिशतकात्, अभिज्ञानशाकुन्तलात् अथवा कादम्बरी। सम्यक्, 29 प्रश्नस्य उत्तरं भवति अभिज्ञानशाकुन्तलात्। अभिज्ञानशाकुन्तले एव भवितव्यानां द्वाराणि भवन्ति सर्वत्र इति वाक्यं तत्र भवति। सम्यक् रूपेण न स्मरामि, मन्ये पञ्चम अङ्के तद् वाक्यम् अस्ति इति। यदि भवस्वदि कश्चन अस्ति चेत् एतदपि स्पष्टं कर्तुम् अर्हति। यावत् मम स्मरणे आगच्छति पञ्चमे अङ्के तद् वाक्यं भवति इति। चतुर्थे अथवा पञ्चमे भवितव्यानां द्वाराणि भवन्ति सर्वत्र तद् वाक्यं कुत्र भवति इत्युक्ते प्रथमे अङ्के वा स्यात् कदाचित्, एतत्तु मम स्मरणे नागच्छति। अस्तु, मेघदूते नास्ति भो, मेघदूते नास्ति। अस्तु, द्वितीये अत्र बहूनां तु कन्फ्यूस् अस्ति। अस्तु, अहं तदपि एकवारं पश्यामि। भवितव्यानां द्वाराणि कदाचित् भवितुम् अर्हति एव, प्रथमाङ्के अपि भवितुम् अर्हति। अस्तु, कालिदासस्य नाटकानि सन्ति
कालिदासस्य यानि यानि नाटकानि सन्ति तानि नाटकानि कीदृशानि सन्ति? दुःखान्तः, सुखान्तः, उत्तेजनान्तः, कल्पनान्तः। वदामः अत्र सम्यक् उत्तरं किं भवति? कालिदासस्य यानि नाटकानि सन्ति तानि नाटकानि कीदृशानि सन्ति? दुःखान्तः अथवा सुखान्तः अथवा कल्पनान्तः अथवा उत्तेजनान्तः। हा, नमस्कारः। हा, नमस्कारः। सम्यक् अस्ति एव। कालिदासस्य यानि नाटकानि सन्ति तानि नाटकानि सुखान्तनाटकानि एव सन्ति एव। हा, इतोपि 10 प्रश्नाः सन्ति। एकवारं पृच्छामि, यदि भवन्तः इच्छन्ति चेत् 10 प्रश्नान् आलोचनां कुर्मः अथवा अत्रैव अद्यतनसत्रं समापयामः। एकवारं वदन्तु। तद् इतोपि केवलं 10 प्रश्नाः सन्ति एव। तान् 10 प्रश्नान् आलोचनां कुर्मः अथवा समापयामः अत्रैव। अवशिष्टाः 10 प्रश्नाः सन्ति, एकवारं सूचयन्तु। हा, तत्तु सम्यक् अस्ति। 30B इति अस्तु, अग्रे कुर्मः एव। मेघस्य विरहस्य कति मासः शेषः अस्ति? मेघः विरहस्य कति मासः सम्प्रति शेषः भवति? मेघदूतात् एव प्रश्नः भवति एव। वदामः अत्र सम्यक् उत्तरं किं भवति? क्षम्यतां, सस् इति भवति एव। सप्तस्थाने षट् चतुरः। वदामः एव। मेघस्य विरहस्य कति मासाः शेषाः सन्ति? अत्र तु भिन्नभिन्नरूपेण उत्तरं भवति। 8 अथवा सी मध्ये षट् इति वदन्ति, केचन सी इति वदन्ति, बहवः 6 मासाः सन्ति इति। डी इति वदन्ति। कति मासाः शेषः अस्ति इति प्रश्नमस्ति, एतदपि द्रष्टव्यम् अस्ति। प्रश्न एकवारं भवन्तः पश्यन्तु किमत्र भवति। कति मासः शेषः अस्ति इति अवशिष्टः भवति। तर्हि मिश्रित उत्तरं भवति। वास्तविकरूपेण अत्र सम्यक् उत्तरं किं भवति? यदा मेघदूत अपि एतत् स्पष्टरूपेण उल्लिखितः अस्ति। तत्र यक्षस्य केवलं 4 मासाः अवशिष्टाः सन्ति। स आषाढस्य प्रथमदिवसे एव किं भवति? सन्देशं प्रेषयति। अतः अवशिष्टः 4 मासाः सन्ति। मन्ये प्रायः द्वितीय अथवा तृतीय श्लोके मेघदूतस्य पूर्वमेघस्य द्वितीय अथवा तृतीय श्लोके तत् स्पष्टं भवति। न स्मरामि, बहुदिनम् अभवत् एव मेघदूतं त्यक्त्वा, न स्मरामि किञ्चित्, किन्तु तत्र 4 मासाः एव अवशिष्टाः सन्ति एव। किञ्चित् स्मरणे स्थापयामः। मेघदूतस्य स्वतन्त्रकक्षामपि कुर्मः, प्रतिदिनम् एकमेकं श्लोकं चर्चां कुर्मः प्रातःकाले इति चिन्तनं भवति एव। मेघस्य मार्गे प्रथमपर्वतः अस्ति रामगिरि, अमरकूटः, विन्ध्याचलः अथवा कैलासः। कैलासः तु न भवितुम् अर्हति, यतो कैलासं प्रति स गच्छति एव। वदामः एव। मेघस्य मार्गे प्रथमः पर्वतः वर्णितः अस्ति। 32A इति अस्ति। शेष अस्थिर। सम्यक् रामगिरि। हाँ, तदपि कदाचित् भवन्तः वक्तुमपि शक्नुवन्ति। रामगिरि इति अपि केचन येषामपि उत्तरमस्ति। शेष अस्ति अन्तिम अवशिष्ट। शेष अस्थिर अर्थ होछि अवशिष्ट। हाँ, सम्यक्। हाँ, तत् अत्र मेघस्य वास्तविकरूपेण मेघस्य मार्ग इति वदति, इत्युक्ते गमनस्य आरम्भः भवति रामगिरितः। अतः सम्यक् उत्तरम् अत्र भवति आम्रकूट इति। आम्रकूटपर्वतस्य एव प्रारम्भिकसमये वर्णनं भवति एव। मेघदूतस्य मङ्गलाचरणे छन्दः अस्ति। मेघदूतस्य यदि भवन्तः मङ्गलाचरणं पश्यन्ति तत्र छन्दः कः अस्ति? मङ्गलाचरणम् इति न, सम्पूर्णमेघदूते अथवा सम्पूर्णमेघदूत कस्मिन् छन्दे रचितम् अस्ति? मन्दाक्रान्त, अनुष्टुप्, उपजाति अथवा साधुल्यविक्रीडितं। वदामः अत्र सम्यक् उत्तरं किं भवति? मेघदूतस्य मङ्गलाचरणे अथवा मेघदूते एव कस्य छन्दस्य अधिकाधिकप्रयोगो भवति? हाँ, पश्यामः चेत् तत्र सम्यक् उत्तरं किं भवति? मेघदूते, सम्पूर्णमेघदूते मन्दाक्रान्तछन्दस्य एव प्रयोगो भवति एव। अग्रे तु अस्माकं सम्पूर्णपूर्वमेघस्य कक्षा आसीत् गूगल् मीट् द्वारा। तत्रापि वयं सम्पूर्णमेघदूतं तत्र चर्चां कृतवन्तः एव। इदानीं या योजना अस्ति तत्र योजनायां किम् अस्ति? इदानीं यूट्यूब् द्वारा अपि वयं मेघदूतं पठामः इति। प्रतिदिनं एकमेकं श्लोकं तत्र चर्चां कुर्मः एव। तस्मिन् समये
तस्यापि अनुकरणम् अथवा अनुगमनं भविष्यत्येव। परवर्ती प्रश्नं पश्यन्तु। सम्पूर्णमेघदूतं खण्डकाव्ये कस्य छन्दस्य प्रयोगः कृतम्? हरिणी, शिखरिणी, स्तब्धरा अथवा मन्दाक्रान्ता? वदामः एकवारम्। अत्रापि किम् उत्तरं भवति? 34 प्रश्नस्य उत्तरं किं सम्यक् उत्तरं भवति? सम्पूर्णमेघदूते कस्य छन्दस्य प्रयोगः कृतम्? सम्यक् एव। अत्र डी ऑप्शन एव भवति। मन्दाक्रान्तछन्दः एव तत्र एव प्रयुक्तः भवति एव। संस्कृतसाहित्यस्य प्रथमं गीतिकाव्यं किम् अस्ति? हर्षचरितम्, अभिज्ञानशाकुन्तलं, मेघदूतम् अथवा ऋतुसंहारः? 35 मन्दाक्रान्ता सम्यक् अस्ति एव। परवर्ती प्रश्नं पश्यामः। संस्कृतसाहित्यस्य प्रथमं गीतिकाव्यं किम् अस्ति? हर्षचरितम्, अभिज्ञानशाकुन्तलं, मेघदूतम् अथवा ऋतुसंहारः? सम्यक् अस्ति। क्षम्यतां भो, एवमपि वदन्ति, भिन्न भिन्न उत्तरं वदन्ति सर्वे। गीतिकाव्यमिति शब्दस्य स्पष्टं भवति। यद् गानं कर्तुं शक्नुमः तद् भवति गीतिकाव्यं। यतोहि तत्र किं भवति? जयदेवस्य गीतागोविन्द गीतिकाव्यम् इति स्पष्टं भवति। अत्रापि संस्कृतसाहित्यस्य प्रथमं गीतिकाव्यं किम् इत्युक्ते मेघदूतं भवति। एतत् स्पष्टं भवतु। यतोहि अभिज्ञानशाकुन्तलम् एकं नाटकम् अस्ति, अतः अयं विकल्पः अशुद्धः भवति। हर्षचरितमपि न भवति। हर्षचरितं किं भवति? एका आख्यायिका भवति। हर्षचरितस्य रचनाकारः कः अस्ति? एकवारम् अत्र कोऽपि वदतु। हर्षचरितस्य रचनाकारः कः अस्ति? एकवारम् अत्र कोऽपि वदतु एव। हर्षचरितं केन विरचितम् इति वदामः। हर्षचरितं केन विरचितं? शीघ्रं किञ्चित्। वाणभट्टः। बहु सम्यक्, बहु सम्यक्, बहु सम्यक्। वाणः इति। अस्तु, अस्तु, तदेव। यतः अत्र सम्यक् उत्तरं भवति मेघदूतम् इति। रिक्तसर्वो भवति लघुपूर्णता गौरवाय सूक्तिः अस्ति। अत्र पश्यन्तु, सूक्तिः कुत्र अस्ति इति पृच्छति एव। रिक्तसर्वो भवति लघुपूर्णता गौरवाय, एषा सूक्तिः कुत्र लभ्यते? सम्यक् उत्तरमस्ति। अत्र मेघदूते एव उपलभ्यते एषा सूक्तिः। परवर्ती प्रश्नं प्रति गच्छामः। यक्षस्य सर्पविधिः, क्षम्यतां, कदा समाप्तं भविष्यति? यक्षस्य सर्पविधिः कदा समाप्तं भविष्यति? माघशुक्ल एकादशी, हरिशयनी एकादशी अथवा कार्तिक देवोत्तम एकादशी? न जाने किमर्थम् अत्र बहूनाम् एवम् आगच्छति एव उत्तरं। यक्षस्य सर्पविधिः कदा समाप्तं भवति? 37%। यक्षस्य सर्पविधिः कदा समाप्तं भवति? सम्यक् एव अस्ति। अत्र देवोत्थान एकादशी भवति। तस्मिन् समये एव यक्षस्य किं भवति? सर्पविधिः एव समाप्तं भवति। तथापि सः विच्छेदः अस्ति, अतः तद् सोढुं न शक्नोति एव। रघुवंशमहाकाव्ये सर्गाः सन्ति। परवर्ती प्रश्न रघुवंशसन्दर्भात् अस्ति। रघुवंशमहाकाव्ये कति सर्गाः सन्ति? वदामः। अत्र सम्यक् उत्तरं किं भवति? 20, 30, 90 अथवा 25? सम्यक् अस्ति एव। 90 सर्गाः सन्ति एव। अत्र सम्यक् उत्तरं किं भवति? 90 सर्गाः एव अत्र सन्ति एव रघुवंशमहाकाव्ये। रघुवंशमहाकाव्यम् उपजीव्यम् अस्ति। रघुवंशमहाकाव्ये कस्य उपजीव्यं काव्यम् अस्ति इति प्रश्नं करोति। महाभारत, रामायण अथवा भागवतपुराण अथवा कोऽपि नास्ति? वदामः। अत्र सम्यक् उत्तरं किं भवति? रघुवंशं कस्मात् एव उद्धृतो भवति? रामायण, महाभारत, भागवतपुराण अथवा कोऽपि नास्ति? सम्यक् एव। रामायणात् एव गृहीतं भवति। यतोहि रघुवंशस्य विषये, अरे रघुवंश कथं महाभारतेन सह सम्बन्धितः भविष्यति भो? रघुवंश अस्ति, अतः तत्र रघु, दशरथ एतेषां विषये वर्णनं भवति, अतः रामायणेन सह सम्बन्धितः भवति। अस्तु, अन्तिमः प्रश्नः अस्ति। कुमारसम्भवमहाकाव्ये सर्गसङ्ख्या का? पूर्वमपि मया उक्तमेव। कुमारसम्भवे महासर्गे महाकाव्ये सर्गसङ्ख्या का अस्ति? 20, 90, 17, 16? वदामः। कुमारसम्भवस्य सम्यक् सम्यक् रामायणम् इति। कुमारसम्भवमहाकाव्ये सर्गसङ्ख्या का अस्ति? 17 सर्गाः सन्ति एव।
कुमारसम्भवे सप्तदश सर्गाः सन्ति। कुमारसम्भवस्य स्वतन्त्रसत्रमेकम् आनीय तत्र इतोपि विस्तृतरूपेण चर्चां कुर्मः एव। अस्तु, तो एतदेव अद्यतनसत्रम् आसीत्, यत्र वयं प्रायः 40 प्रश्नान् चर्चां कृतवन्तः। कालिदासस्य कृति, तस्य रचनासन्दर्भे भावयामि भवन्तः अपि सकुशलम् अत्र भागं गृहीतवन्तः, प्रश्नान् अपि आलोचनामध्ये स्वीकृतवन्तः। अतः सर्वेषां कृते धन्यवादः, नमस्कारः। यदि किमपि प्रोष्ठव्यः अस्ति तर्हि पृच्छन्तु एव अत्र। यदि किमपि प्रष्टुम् इच्छन्ति तर्हि भवन्तः पृच्छन्तु, प्रष्टुम् अर्हन्ति। येषां नास्ति ते लेफ्ट् भवितुम् अर्हन्ति एव, गन्तुं शक्नुवन्ति एव। एकः निमेषः एव अस्ति, यदि किमपि प्रष्टुम् इच्छन्ति चेत् पृच्छन्तु कस्मिंश्चित् विषये। धन्यवादः सर्वेषां कृते। नमस्कारः। रश्मिताजी नमस्कारः, अन्नपूर्णाजी नमस्कारः, सौम्यरञ्जनः नमस्कारः जी, पार्वतीजी नमस्कारः। नमस्कारः सर्वेषां कृते, धन्यवादः। शुभरात्रि। श्वः आरभ्य किञ्चित् इतोपि श्रमं कुर्मः, यतोहि परीक्षा अपि अत्यन्तं निकटे अस्ति। अतः श्वः आरभ्य यथा प्रयासं वयं सत्रद्वयं कक्षां कुर्मः एव। अस्तु, यतोहि सन्देहः कस्यापि नास्ति, अत्र एव समाप्तं कुर्मः। शुभरात्रि, नमस्कारः, धन्यवादः सर्वेषां कृते।